श्रीराम सहस्रनाम स्तोत्रम विनियोगः। ओम अस्य श्री राम सहस्रनाम स्तोत्र महामंत्रस्य भगवन् ईश्वर ऋषिः अनुष्टुप् छन्दः। श्रीरामः परमात्मा देवता श्रीमन् महाविष्णुरिति बीजं गुणभिन्न निर्गुणो महानीति शक्तिः संसारतारको राम इति मंत्रः सच्चिदानंद विग्रह इति कीलकम् अक्षयः पुरुषः साक्षीति कवचम् अजेयः सर्वभूतानाम् इत्यस्त्रम् राजीवलोचनः श्रीमन् इति ध्यानम्। श्रीराम प्रीत्यर्थे दिव्य सहस्रनाम जपे विनियोगः। नीलाम्बुजश्यामलकोमलाङ्गं सीताशमारोपितवामभागं पाणौ महासायकचारुचापं नमामि रामं रघुवंशनाथं। श्री परमात्मने नमः। अथ स्तोत्रम्। राजीवलोचनः श्रीमान् श्रीरामो रघुपुङ्गवः रामभद्रः सदाचारो राजेन्द्रो जानकीपतिः अग्रगण्यो वरेण्यश्च वरदः परमेश्वरः जनार्दनो जितामित्रः परार्थेकप्रयोजनः विश्वामित्रप्रियो दान्तः शत्रुजिच्छत्रुतापनः सर्वज्ञः सर्वदेवादि शरण्यो वालिमर्दनः ज्ञानभाव्यो परिच्छेद्यो वाग्मी सत्यव्रतः शुचिः ज्ञानगम्यो दृढप्रज्ञः खरध्वंसी प्रतापवान् द्युतिमानात्मवान् वीरो जितक्रोधो अरिमर्दनः विश्वरूपो विशालाक्षः प्रभु परिव्रलो दृढः एषः खड्गधरः श्रीमान् कौसलेयो नसूयकः विपुलांशो महोरस्कः परमेष्टिपरायणः सत्यव्रतः सत्यसङ्गो गुरुः परमधार्मिकः लोकज्ञो लोक्यवध्यश्च लोकात्मा लोककृत्परः अनादिभगवन् सेव्यो जितमायो रघुद्वः रामो दयाकरो दक्षः सर्वज्ञः सर्वपावनः ब्रह्मण्यो नीतिमान् गोप्ता सर्वदेवमयो हरिः सुन्दरः पीतवासाश्च सूत्रकारः पुरातनः सौम्यो महर्षिको दण्डे सर्वज्ञः सर्वकोविदः कवि सुग्रीववरदः सर्वपुण्याधिप्रदः भव्यो जितारिसंवर्गो महोदारो घनासनः सुकीर्तिरादिपुरुषः कान्तः पुण्यकृतागमः अकल्मषश्चतुर्बाहु सर्वावासो दुराशदः स्मितभासी निवृत्तात्मा स्मृतिमान वीर्यवान् प्रभु धीरो दान्तो घनश्यामः सर्वायुधविशारदः अध्यात्मयोगनिलयः सुमना लक्ष्मणाग्रजः सर्वतीर्थमयं शूरः सर्वयज्ञफलप्रदः यज्ञस्वरूपी यज्ञेशो जरामरणवर्जितः वर्णाश्रमकरो वर्गी शत्रुजित्पुरुषोत्तमः विभीषणप्रतिष्ठाता परमात्मा परात्परः प्रमाणभूतो दुर्गेयः पूर्णः परपुरञ्जयः अनन्तदृष्टिरानन्दो धनुर्वेदो धनुर्धरः गुणाकरो गुणश्रेष्ठः सच्चिदानन्दविग्रहः अविवन्द्यो महाकायो विश्वकर्मा विशारदः विनीतात्मा वीतरागः तपस्वीशो जनेश्वरः कल्याणप्रकृतिः कल्पः सर्वेशः सर्वकामदः अक्षयः पुरुषः साक्षी केशवः पुरुषोत्तमः
लोकाध्यक्षो महामायो विभीषणवरप्रदः आनन्दविग्रहो ज्योतिर्हनुमत्प्रभुरव्ययः भाजिष्णुः साहनो भोक्ता सत्यवादी बहुश्रुतः सुखदा कारणं कर्ता भवबन्धं विमोचनं देवचूडामणिर्नेता ब्रह्मण्यो ब्रह्मवर्धनः संसारोत्तारको रामः सर्वदुःखविमोक्षकृत् विद्वत्तमो विश्वकर्ता विश्वहर्ता च विश्वधृत् नित्यो नियत्कल्याणः सीताशोकविनाशकृत् काकुत्स्थपुण्डरीकाक्षो विश्वामित्रभयापः मारीचमथनो रामो विराघवपण्डितः दुःस्वप्ननाशनो रम्यः किरीटीत्रिदशाधिपः महाधनुर्महाकायो भीमो भीमपराक्रमः तत्स्वरूपी तत्त्वज्ञः तत्त्ववादी सुविक्रमः भूतात्मा भूतकृत्स्वामी कालज्ञानी महापटुः अनिर्विष्णो गुणग्राही निष्कलङ्कः कलङ्कः स्वभावभद्रशत्रुघ्नः केशवस्ताणुरीश्वरः भूतादिशम्भुरादित्यः स्तविष्टः शाश्वतो ध्रुवः कवची कुण्डली चक्री खड्गी भक्तजनप्रियः अमृत्युर्जन्मरहितः सर्वजित् सर्वगोचरः अनुत्तमो प्रमेयात्मा सर्वादिगुणसागरः समः समात्मा समगो जटामुकुटमण्डितः अजेयः सर्वभूतात्मा विश्वक्सेनो महातपः लोकाध्यक्षो महाबाहुर्मृतो वेदवित्तमः सहिष्णु सद्गतिः शास्ता विश्वयोनिर्महाद्युतिः उतीन्द्र ऊर्जितः प्रांशुर्रूपेन्द्रो वामनो बलिः धनुर्वेदो विधाता च ब्रह्मा विष्णुश्च शङ्करः हंसो मरीचि गोविन्दो रत्नगर्भो महामतिः व्यासो वाचस्पति सर्वा दर्पितासुरमर्दनः जानकी वल्लभः पूज्यः प्रकटः प्रीतिवर्धनः सम्भवो अतीन्द्रियो वेद्यो निर्देशो जामवत्प्रभु मदनो मथनो व्यापी विश्वरूपो निरञ्जनः नारायणोऽग्रणीर्साधुर्जटायुर्प्रीतिवर्धनः नेकरूपो जगन्नाथ सुरकायहितं स्वयंभुः जितक्रोधो जितारातिः प्लवगाधिपराजयत् वसुधः सुभुजो नेका मायो भव्यप्रमोदनः चण्डासु सिद्धिदः कल्पः शरणागतवत्सलः अगदो रोगहर्ता च मन्त्रज्ञो मन्त्रभावनः सौमित्रीवत्सलो धुर्यो व्यक्ता व्यक्तस्वरूपधृक् वसिष्ठो ग्रामणी श्रीमान् अनुकूलः प्रियङ्वदः अतुलः सात्विको धीरः सरासनविशारदः ज्येष्ठः सर्वगुणोपेतः शक्तिमास्ताटकान्तकः वैकुण्ठः प्राणिना प्राणः कमठः कमलापतिः गोवर्धनधरो मत्स्य रूपः कारुण्यसागरः कुम्भकर्णप्रभेत्ता च गोपी गोपालसम्वृतः मायावी स्वापनो व्यापी रेणुकेयबलापः पिनाकमथनो वन्द्यः समर्थो गरुडध्वजः लोकत्रयाश्रयो लोक भरितो भरताग्रजः श्रीधरः सद्गतिर्लोक साक्षी नारायणो बुधः मनोवेगी मनोरूपी पूर्णः पुरुषपुङ्गवः यदुश्रेष्ठो यदुर्पतिर्भूतावासः सुविक्रमः तेजोधरो धराधारश्चतुर्मूर्तिर्महानिधिः चारूरमर्दनो दिव्यः शान्तो भरतवन्दितः शब्दातिगो गम्भीरात् कोमलाङ्गः प्रजागरः लोकगर्भः शेषसायी क्षीराब्धिनिलयोमलः आत्मयोनिर्दीनात्मा सहस्राक्षः सहस्रपात् अमृतासुरमहागर्भो निवृत्त्या विषयस्पृहः त्रिकालज्ञो मुनिः साक्षी विहाय शकते कृतिः पर्जन्यः कुमुदो भूता वासः कमललोचनः श्रीवत्सवक्षा श्रीवासो वीरः लक्ष्मणाग्रजः
लोकाभिरामो लोकारिमर्दनः सेवकप्रियः सनातनतमो मेघ श्यामलो राक्षसात्कृत दिव्यायुधधरः श्रीमान् प्रमेयो जितेन्द्रियः भूदेववन्द्यो जनक प्रियकृत्प्रपितामहः उत्तमः सात्विकः सत्यसङ्गस्त्रिविक्रमः सुब्रतः सुलभः सूक्ष्मः सुघोषः सुखदा सुधीः दामोदरोच्युतः सारङ्गी वामनो मथुराधिपः देवकी नन्दनः सौरी सूरः कैटवमर्दनः सप्ततालप्रभेत्ता च मित्रवंशप्रवर्धनः कालस्वरूपी कालात्मा कालः कल्याणदः कविः संवत्सरः ऋतुपक्षो ह्ययनं दिवसो युगः स्तभ्यो विविक्तो निर्लेपः सर्वव्यापी निराङ्कुलः अनादिनिधनं सर्वलोकपूज्यो निरामयः रसो रसज्ञः सारज्ञो लोकसारो रसात्मकः सर्वदुःखतिगो विद्या राशि परमगोचरः शेषो विशेषो विगतः कलमसो रघुनायकः वर्णश्रेष्ठो वर्णवाद्यो वर्ण्यो वर्ण्यगुणाज्वलो कर्मसाक्षिमरश्रेष्ठो देवदेवः सुखप्रदः देवाधिदेवो देवर्षि देवासुरनमस्कृतः सर्वदेवमयश्चक्रे सारङ्गपाणिरनुत्तमः मनोबुद्धिरहङ्कारः प्रकृतिपुरुषोऽव्ययः अहिल्यापावनः स्वामी पितृभक्तो वरप्रदः न्यायो न्यायी नयी श्रीमान् न्ययो नगधरो ध्रुवः लक्ष्मी विश्वभरा भर्ता देवेन्द्रो बलिमर्दनः बाणारिमर्दनो यज्वा अनुत्तमो मुनिसेवितः देवाग्रणी शिवध्यान तत्परः परमः परः सामगानप्रियो क्रूरः पुण्यकीर्तिसुलोचनः पुण्यः पुण्याधिका पूर्व पुण्यः पूरयिता रविः जटिलः कलमसाध्वान्त प्रभञ्जनविभावसुः अव्यक्तलक्षणो व्यक्तो दशास्य द्वीपकेसरी कलानिधि कलारूपो कमलानन्दवर्धनः जयोजितारि सर्वादि समनुभवभञ्जनः अलङ्करेष्णु प्रचलो रोचिष्णु विक्रमोत्तमः अंशुशब्दपति शब्द गोचरो रञ्जनो रघुः निःशब्द प्रणवो माली स्थूला सूक्ष्मो विलक्षणः आत्मयोनिर्योनिश्च सप्तजिह्वसहस्रपात् सनातनतमस्त्रग्वी पेशलो जविनाम्बरः शक्तिमान् शङ्खभृन्नाथ गदा पद्मरथाङ्गभृत् निरीहो निर्विकल्पश्च चिद्रूपो वित्तसाध्वसः शताननः सहस्राक्ष शतमूर्तिर्घनप्रभा हृतपुण्डरीकशयनः कठिनो द्रव एव च उग्रो गृहपति कृष्णो समर्थो अनर्थनाशनः अधर्मशत्रुरक्षोघ्न पुरुहूतः पुरुष्टुतः ब्रह्मगर्भो बृहद्गर्भो धर्मधेनुर्धनागमः हिरण्यगर्भो ज्योतिष्मान् सुल्ललाटः सुविक्रमः शिवपूजारतः श्रीमान् भवानी प्रियकृद्वसी नरो नारायणः श्यामः कपर्दी नीललोहितः नरो नारायणः श्यामः कपर्दी नीललोहितः रुद्रः पशुपतिस्ताणुर्विश्वामित्रो द्विजेश्वरः मातामहो मातरिश्वा विरिञ्चो विष्टरस्रवा अक्षोभ्य सर्वभूतानां चण्डः सत्यपराक्रमः वालखिल्यो महाकल्पः कल्पवृक्षः कलाधरः निदाघस्तपनो मोघ लक्षणः परबलाप्रहेत् कबन्धमथनो दिव्यः कम्बुग्रीवः शिवप्रियः शङ्खो नीलः सुनिष्पन्नः सुलभः शिशिरात्मकः अंशसृष्टोतिथिसूरः प्रमाथी पापनाशकृत् वसुस्रवाकव्यवाह प्रतप्तो विश्वभोजनः रामो नीलोत्पलश्यामो ज्ञानस्कन्दो महाद्युतिः पवित्रपादपापारिर्
मणिर्पूरो नभो गतिः उत्तारणो दुष्कृतिः दुर्घोषो दुस्सहो भयः अमृतेशो अमृतवपुर्धर्मी धर्मकृपाकरः भर्गो विवस्वाननादित्यो योगाचार्यो दिवस्पतिः उदारकीर्तिरुद्योगी वाङ्मयः सन्मयः नक्षत्रमाली नाकेशः स्वाधिष्ठान षडाश्रयः चतुर्वर्गफलो वर्णी शक्तित्रयफलं निधिः निधानगर्भो निर्व्याज्यो गिरीशो व्यालमर्दनः श्रीवल्लभ शिवारम्भ शान्तिर्भद्रसमञ्जसः भूयसो भूतिकृद्भूतिर्भूषणो भूतवाहनः अकायो भक्तकायस्त कालज्ञानी महाबटो परार्थवृत्तिरचलो विविक्तः श्रुतिसागरः स्वाभावभद्रो मध्यस्थ संसारभयनाशनः वेद्यो वैद्यो वियज्ञोक्ता सर्वामरमुनीश्वरः सुरेन्द्रः कर्णं कर्म कर्मकृत्कर्मधोक्षजः ध्येयो धूर्योधराधीशा सङ्कल्पः सर्वरीपतिः परमार्थगुरुवृद्यः शुचिराश्रितवत्सलः विष्णु जिष्णु विभुयज्ञो यज्ञेशो यज्ञपालकः प्रभविष्णुग्नसब्विष्णु लोकात्मा लोकभावनः केशव केशिहाकाव्यः कविकारणकारणं कालकर्ता कालशेषो वासुदेवः पुरुष्टुतः आदिकर्ता वराहश्च माधवो मधुसूदनः नारायणो नरो हंसो विश्वक्सेनो जनार्दनः विश्वकर्ता महायज्ञो ज्योतिष्मान् पुरुषोत्तमः वैकुण्ठ पुण्डरीकाक्ष कृष्ण सूर्यसुरार्चिता नारसिंहो महाभीमो वक्रदृष्टो नखायुधः आदिदेवो जगत्कर्ता योगीशो गरुडध्वजः गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः पद्मनाभो हृषीकेशो धाता दामोदरप्रभु त्रिविक्रमस्त्रिलोकेशो ब्रह्मेश प्रीतिवर्धनः वामनो दुष्टदमनो गोविन्दो गोपवल्लभः भक्तप्रियच्युतः सत्यकीर्तिर्धृतिस्मृतिः कारुण्यकरुणो व्यासः पापः शान्तिवर्धनः सन्न्यासी शस्त्रतत्त्वज्ञो मन्दराद्रिनिकेतनः बद्रीनिलयः शान्तस्तपस्वी वैद्युतः प्रभः भूतावासो गुहावासः श्रीनिवासः श्रियः पतिः तपोवासो मुदावासः सत्यवासः सनातनः पुरुषः पुष्करः पुण्यः पुष्कराक्षो महेश्वरः पूर्णमूर्ति पुराणज्ञः पुण्यदा पुण्यवर्धनः शङ्खी चक्री गदा सारङ्गी लाङ्गली मुसली हली किरीटी कुण्डली हारी मेखली कवची ध्वजी योद्धा जेता महावीर्यः शत्रुजिच्छत्रुतापनः शास्ता शास्त्रकारः शास्त्रं शङ्करं शङ्करस्तुतः सारथी सात्विकः स्वामी सामवेदप्रियः समः पवनः साहसः शक्तिः सम्पूर्णाङ्गसुमृद्धिमान् स्वर्गदा कामदा श्रीदा कीर्तिदो कीर्तिनाशनः मोक्षदा पुण्डरीकाक्ष क्षीराब्धिकृतकेतनः सर्वात्मा सर्वलोकेशः प्रेरकः पापनाशनः सर्वदेवो जगन्नाथ सर्वलोकमहेश्वर सर्गस्त्यन्तकृद्देवः सर्वलोकसुखावः अक्षयः शाश्वतोऽनन्तो क्षयवृद्धिविवर्जितः निर्लेपो निर्गुणः सूक्ष्मो निर्विकारो निरञ्जनः सर्वोपाधिविनिर्मुक्तः सत्तामात्रव्यवस्थितः अधिकारी विभुनित्य परमात्मा सनातनः अचलो निर्मलो व्यापी नित्यः तृप्तो निराश्रयः श्यामो युवा लोहिताक्षो दीप्तास्योऽमृतभाषणः आजानुबाहुषुमुखः सिंहस्कन्दो महाभुजः सत्यवान् गुणसम्पन्नः स्वयं तेजासु दीप्तिमान् कालात्मा भगवन् कालः कालचक्रप्रवर्तकः
नारायणः परं ज्योतिः परमात्मा सनातनः विश्वशृङ्गी विश्वगोप्ता च विश्वभोक्ता च शाश्वतः विश्वेश्वरो विश्वमूर्तिर्विश्वात्मा विश्वभावनः सर्वभूतसुहृच्छातः सर्वभूतानुकम्पनः सर्वेश्वरेश्वरः सर्वः श्रीमानाश्रितवत्सलः सर्वगः सर्वभूतेशः सर्वभूताशयस्थितः अभ्यन्तरस्तमसश्चेता नारायणं परः अनादिनिधनस्त्रष्टा प्रजापतिर्पतिर्हरि नारसिंहो हृषीकेश सर्वात्मा सर्वदृग्वशी जगत्स्थुश्चैव प्रभुर्नेता सनातनः कर्ता धाता विधाता च सर्वेषां प्रभुरीश्वरः सहस्रमूर्धा विश्वात्मा विष्णु विश्वदृग्व्ययः पुराणपुरुषस्त्रष्टा सहस्राक्षः सहस्रपात् तत्त्वं नारायणो विष्णुर्वासुदेवः सनातनः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः परं ज्योति परं धाम पराकाशः परात्परः अच्युतः पुरुषः कृष्णः शाश्वतः शिव ईश्वरः नित्यः सर्वगतस्ताणुर् उग्रः साक्षी प्रजापतिः हिरण्यगर्भः सविता लोककृद्लोकभृद्विभुः रामः श्रीमान् महाविष्णुर्जिष्णो देवहितावः तत्त्वात्मा तारकं ब्रह्म शाश्वतः सर्वसिद्धिदः आकारवाच्यो भगवन् श्रीभुर्नीलापतिः पुमान् सर्वलोकेश्वरः श्रीमान् सर्वज्ञः सर्वतोमुखः स्वामी सुशीलः सुलभः सर्वज्ञः सर्वशक्तिमान् नित्यः सम्पूर्णकामश्च नैसर्गिकसुहृत्सुखी कृपापीयूषजलधि शरण्यः सर्वदेहिनां श्रीमन्नारायणः स्वामी जगतां पतिरीश्वरः श्रीशाशरण्यो भूतानां संसृताभीष्टदायकः अनन्तः श्रीपतिर्रामो गुणभिन्नुर्गुणो महान् इति आनन्दरामायणे वाल्मीकये श्रीरामसहस्रनामस्तोत्रं सम्पूर्णम्।